ओम गुरवे नमः। सर्वेभ्यो नमो नमः। अधुना अहम् अज्ञातकवेः मराठी भाषायाम् एकां काव्यरचनां संस्कृतानुवादितं कृत्वा पठामि। काव्यस्य नाम भक्तस्य देवेन सह संवादः। संवृत्तमन्दिरात् बाह्यतोऽहं देवाय पुष्पाणि अर्पयम्। शनैः एव द्वारस्य पृष्ठतः तेन मम भयं दृष्टम्। न भजनं न प्रार्थनां न गायं कान्यपि गीतानि। यत् कथयितुम् ऐच्छमहम् अवदन् नयनाश्रूणि। कुतः आगतस्य कर्णध्वनेः किञ्चित् निश्चितिः कृता मया। नैवेद्यस्य स्थालिकां न आनयम् अहम् इति ज्ञातं मया। मार्गे मिलद् बुभुक्षुः। हे देव प्रस्थिते मयि गृहीत्वा नैवेद्यम्। अददं तव नैवेद्यग्रासं तस्मै त्वाहम्। मुखमुग्धभावाः सन्नकण्ठाः अभवन् तस्य। उपकारज्ञानम् अवदतां नयने तस्य। मन्दमेव कृतं तेन अशक्तोदरेण तृप्तेः उद्गीरणम्। अस्फुटाशीर्वादोऽपि दत्तः ताभ्यां शुष्काधराभ्याम्। क्षमस्व हे देव न आनयम् अत्राहं तव नैवेद्यम्। देवः अवदत् रे मुग्ध तत्राहमेव अकरवं तं ग्रहणम्। तिष्ठसि गृहे एव न आयाहि मम मन्दिरम्। पश्य ते आयुषः रज्जुः भवति दीर्घा कथम्। लघुबालेषु अन्विष्य मां भवेयम् अहं पुष्पपत्रेषु। लप्स्यसे तत्रैव मां दीनदुर्बलानां मनस्सु। मह्यमपि न रोचते मन्दिरशोभातिशयः अयम्। तवैव प्रतीक्षां करिष्यामि निर्धनरूपेणाहम्। धन्यवादाः।